अधुना उत्तराणि दद्मः। यैः प्रथमभाषारूपेण संस्कृतं चितमासीत् तेषां कृते अयं प्रथमः भागः पूर्वं क्रियते, अनन्तरं द्वितीयो भागः अपि करिष्यते। अधोलिखितं गद्यांशं पठित्वा प्रश्नानां विकल्पात्मकोत्तरेभ्यः उचिततमम् उत्तरं चिनुत। पठामः गद्यांशम्। उल्लालराज्यं किञ्चन लघुसंस्थानं तत्सम्पद्भरितमासीत्। प्रजाः च सन्तोषेण जीवन्ति स्म तत्र। तत्र एलालवङ्गमरीचादीनामुत्पत्तिः अधिका। तानि क्रेतुं विदेशीयाः बहवः आयान्ति स्म। सम्पत्तिकारणतः तस्य संस्थानस्य राजा विलासप्रियः जातः। गच्छता कालेन तस्य मद्यपानप्रवृत्तिः अधिका जाता। वाणिज्यार्थम् आगताः पोर्तुगीसाः कदाचित् कांश्चन प्रदेशान् जित्वा भारते स्वशासनम् आरब्धवन्तः। उल्लालसंस्थानस्य राज्ञे अधिकाधिकं मद्यं दत्त्वा ते तस्य गाढां मैत्रीं सम्पादितवन्तः। राज्ञः मद्यसेवनप्रवृत्तिः यदा अधिका जाता तदा राज्ञी अभयादेवी तं बहुधा बोधितवती। तथापि राज्ञः व्यवहारे कोऽपि परिष्कारः न जातः। अथ कदाचित् पोर्तुगीसैः प्रेरितः राजा तेषां केन्द्रं गत्वा तत्रैव वासम् आरब्धवान्। मद्यपानाय यत् मद्यं क्रेतव्यं तन्निमित्तं स्वसंस्थानमेव पोर्तुगीसाधीनं कृतवान् सः। राजा यदा पोर्तुगीसकेन्द्रे वासम् आरब्धवान् तदा मन्त्रिभिः बोधिता राज्ञी संस्थानरक्षणाय स्वयं शासनसूत्रं गृहीतवती। राजानं देशद्रोहित्वेन उद्घोषितवती च। पोर्तुगीसजनाः राज्ञा दत्तं पत्रं गृहीत्वा उल्लालसंस्थानमागताः। अभया देवी तैः आनीतं पत्रं दृष्ट्वा क्रुद्धा सती तत् पत्रं विच्छिद्य क्षिप्तवती। वयं युद्धं सम्मुखीकर्तुं सज्जाः, किन्तु देशम् अन्याधीनं न करिष्यामः एव इति धैर्येण अवदत् सा। एतस्मात् क्रुद्धाः पोर्तुगीसाः ससैन्यं युद्धाय आगताः। अभया देवी प्रतिवेशिराज्यानां साहाय्यं याचितवती। केचन राजानः साहाय्यार्थम् आगताः। पोर्तुगीसाः उल्लालराजं पुरतः संस्थाप्य युद्धम् अकुर्वन्। एतस्मिन् युद्धे पोर्तुगीसानां पराजयः जातः। ते पलायनम् अकुर्वन्। उल्लालराजः अपि पलायनं कुर्वन् बाणेन आहतः सन् रणरङ्गे अपतत्। पोर्तुगीसाः तं परित्यज्य धावितवन्तः। एकाकितया भूमौ पतितं राजानम् अभया देवी राजभवनम् आनीतवती। वैद्याः तस्य विशेषोपचारं कृतवन्तः, किन्तु ततः प्रयोजनं किमपि न सिद्धम्। स्वदोषार्थं राज्ञीं क्षमां याचन् राजा प्राणवियोगं प्राप्तवान्। राज्ञी तस्य अन्त्यसंस्कारं निर्वर्तितवती। ततः तया धर्मेण शासनं कृतं। स्वदेशस्य रक्षणार्थं धैर्येण युद्धं कृतवत्याः स्वातन्त्र्यप्रियायाः अभया देव्याः चरितं निश्चयेनास्ति प्रेरणादायकं ननु। अधुना गद्यांशाधारेण उत्तराणि दद्मः। सम्पत्तिकारणतः राजा विलासप्रियः जातः इति वाक्ये सम्पत्तिकारणतः इति पदे प्रयुक्तः तद्धितप्रत्ययः कस्याः विभक्त्याः अर्थे अस्ति? सम्पत्तिकारणतः। एकं सूत्रमस्ति पञ्चम्यास्तसिल्। तसिल् प्रत्ययः पञ्चम्यर्थे भवति। अतः अत्र कारणतः तसिल् प्रत्ययः विद्यते। शुद्धमुत्तरमस्ति पञ्चमी।
एला लवंग मरीचादीनाम् उत्पत्तिः कुत्राधिका जायते स्म? उल्लाल प्रान्ते। उल्लालराजस्य मद्यपानप्रवृत्तिः केषां कारणेन वर्धिता? पोर्तुगीसानां। पोर्तुगीसाः तत्र आगताः, ते मद्यं दत्तवन्तः राज्ये, अतः मद्यपानप्रवृत्तिः अधिका जाता। पोर्तुगीसैः सह युद्धं कर्तुम् अभयादेवी केषां साहाय्यं याचितवती? गद्यांशे आसीत् प्रतिवेशि राज्यानां साहाय्यम्। युद्धभूमौ एकाकितया कः पतितः आसीत्? पोर्तुगीसाः तु पलायिताः आसन्, राजा एव एकाकितया पतितः आसीत्। उल्लाल राजा। स्वप्राणवियोगात् पूर्वं राजा किं कृतवान्? क्षमां याचितवान् खलु। राज्ञीम् अभयादेवीं क्षमां याचितवान्। वयं युद्धं सम्मुखीकर्तुं सज्जाः, किन्तु देशम् अन्याधीनं न करिष्यामः एव इत्युक्तिः कस्याः आसीत्? राज्ञ्याः आसीत्। उल्लाल राज्यस्य राजमहिषी अभयादेवी उक्तवती। जीवन्ति स्म इति पदद्वयस्य मिलित्वा अर्थः जीवन्ति स्म। स्म इति भूतकालिकप्रयोगः, अतः अत्र प्रथमपुरुष बहुवचनस्य अपेक्षा अस्ति, अतः अजीवन् शुद्धमुत्तरम्। जीवन्ति स्म अर्थात् अजीवन्। संस्थानरक्षणाय स्वयं शासनसूत्रं ग्रहीतुम् अभयादेवी केन उपदिष्टा? गद्यांशे अस्ति मन्त्रिभिः बोधिता। बोधिता उपदिष्टा समानमस्ति मन्त्रिभिः। अधुना अधोलिखितान् श्लोकान् पठित्वा प्रश्नानां विकल्पात्मकोत्तरेभ्यः उचिततमम् उत्तरं चिनुत। न देवो विद्यते काष्ठे न पाषाणेन मृण्मये, भावे हि विद्यते देवः तस्माद् भावो हि कारणम्। द्वितीयः श्लोकः। दातृत्वं प्रियवक्तृत्वं धीरत्वम् उचितज्ञता, अभ्यासेन न लभ्यन्ते चत्वारः सहजा गुणाः। तृतीयः श्लोकः। अर्थं महान्तमासाद्य विद्यामैश्वर्यमेव वा, विचरत्य समुन्नद्धो यः स पंडित उच्यते। जनिता चोपनेता च यस्तु विद्यां प्रयच्छति, अन्नदाता भयत्राता पञ्चैते पितरः स्मृताः। सुपुत्रो यः पितुर्मातुः भूरिभक्तिसुधारसैः, निर्वापयति संतापं शेषास्तु कृमिकीटकाः। दुर्जनः प्रियवादी च नैतद्विश्वासकारणं, मधु तिष्ठति जिह्वाग्रे हृदये तु हलाहलम्। प्रश्नः अस्ति। पद्यांशानाम् आधारेण प्रश्नानाम् उत्तराणि देयानि सन्ति। मधु तिष्ठति जिह्वाग्रे हृदये तु हलाहलम् इत्युक्त्या कविः वर्णनं करोति। कस्य वर्णनं करोति? मधु तिष्ठति जिह्वाग्रे हृदये तु हलाहलम्। यः दुर्जनः अस्ति, दुर्जनस्य वर्णनं, यः मृदुभाषी दुर्जनः वर्तते, अतः प्रियवादिनः दुर्जनस्य वर्णनं करोति कविः अत्र। उपरि लिखितश्लोकानुसारं देवस्य अस्तित्वे किं कारणम्? देवस्य अस्तित्वे भावे हि विद्यते देवः, अतः भावो हि कारणम्। पंचपितृषु कः न गृह्यते? राज्यमन्त्री, अन्नदाता, जन्मदाता, गुरुः। अन्नदाता, जन्मदाता, गुरुः एतेषां पितॄणां वर्णनं श्लोके वर्तते, पितृषु गणना वर्तते, परन्तु राज्यमन्त्री पिता न भवति। धीरत्वं कीदृशः गुणः? धीरत्वं
सहजः गुणः, साहजिकः गुणः। प्रभूतं धनं विद्याम् ऐश्वर्यं च प्राप्य पंडितजनः कथं विचरति। पंडितजनः यः वास्तविकः पंडितः वर्तते सः प्रभूतं बहुधनं प्राप्य अपि बहुविद्यां प्राप्य अपि ऐश्वर्यं प्राप्य अपि कथं तस्य व्यवहारः भवति। अगर्वितः सन् गर्वपूर्णः व्यवहारः न भवति। तत्र अस्ति श्लोके श्लोके अस्ति विचरति असमुन्नद्धो। असमुन्नधो असमुन्नद्धो इत्यस्य अर्थः अस्ति गर्वरहितः अगर्वितः सन् पंडितः भवति। भक्तिसुधारसैः इति पदे कविना कः अलङ्कारः प्रयुक्तः। भक्तिसुधारसैः अत्र अनुप्रासालङ्कारः सकारस्य प्रयोगात् सुसैः अतः अनुप्रासालङ्कारः वर्तते। उचिततमं विकल्पं चित्वा अधोलिखितप्रश्नानाम् उत्तरं प्रदत्ता। समावेशि कक्षे भाषाशिक्षकः अध्यापनसमये किं करोति। समावेशि कक्षे प्रश्नस्य यदि सम्यक्तया ज्ञानं भवति चेत् उत्तरं सम्यक्तया वयं चेतुं शक्नुमः। समावेशि कक्षे समावेशि कक्षा कीदृशी भवति यत्र सर्वविधबालकाः भवन्ति उत्तमाः अनुत्तमाः शारीरिकरूपेण अक्षमाः क्षमाः। अतः भाषाशिक्षकः अध्यापनसमये विद्यालये तेषां षट्होराः शान्ततया समाप्ताः स्युः इति सुनिश्चितं कुर्यात्। समययापनम् अध्यापकस्य कार्यं नास्ति। दुर्बलछात्राणां साहाय्यं कर्तुं पतिभावतः छात्रान् निर्दिशेत् न स्वामीभावतः। न स्वामीभावः अध्यापके न भवेत्। भिन्नायाः अधिगम शैल्याः उपयोगं कृत्वा तेषाम् अधिगमप्रक्रियायां सहयोगं कुर्यात्। तैः सह व्यवहारं कर्तुं विशिष्टशिक्षाविदं नियोक्तुं प्राचार्याय निवेदनं कुर्यात्। न तृतीयः विकल्पः साधुः। भिन्ना विविधा अधिगम शैली प्रयोक्तव्या अस्ति यस्मात् सर्वेभ्यः अधिगमः शिक्षणं सुकरं भवतु। भाषायां दक्षतायाः कृते अधस्तनेषु किं सर्वाधिकं महत्त्वपूर्णं। भाषायां दक्षता अपेक्षिता तदर्थं सर्वाधिकं महत्त्वपूर्णं किमस्ति। स्वल्पमूल्यानां विनामूल्यानां वा शिक्षणसामग्रीणाम् उपयोगः। शिक्षणसामग्रीणाम् उपयोगः करणीयः परन्तु स्वल्पमूल्यानां विनामूल्यानां वा इति विशेषणानि दत्तानि अतः अयं विकल्पः तथा उचितः न प्रतिभाति। शुद्धोच्चारणेन सह पठनं पाठ्यपुस्तके पाठस्यान्तस्यानाम् अभ्यासप्रश्नानां समाधानं शुद्धतायाः धाराप्रवाहस्य च विकासः। चतुर्थः विकल्पः साधु। कथञ्चिदपि बहूनां शिक्षणसामग्रीणाम् उपयोगं कृत्वा शुद्धतायाः धाराप्रवाहस्य च विकासः करणीयः। अतः चतुर्थः विकल्पः साधु। एकः प्रभावकारी भाषाशिक्षकः किं करोति। सामूहिककार्यं युगलकार्यं च न्यूनं करिष्यति। न अध्यापकस्य कथनसमयस्य वर्धनं करिष्यति। व्याख्यानस्य वर्धनं करिष्यति। न विद्यार्थिनः कथनसमयस्य वर्धनं करिष्यति। आम्
विद्यार्थिनः कथनसमयं न्यूनं करिष्यति न। अन्तःक्रियात्मकशिक्षणं समीचीनं भवति। अतः अधिकाधिकम् अवसराः विद्यार्थिनः कृते प्रदेयाः भवन्ति। विद्यार्थिनः कृते कथनसमयस्य वर्धनं करिष्यति, तदैव भाषा विद्यार्थिनां मुखतः बहिरागच्छति। अक्षरसमृद्धं वातावरणम् एकम् अभिन्नम् अङ्गम् अस्ति। अक्षरसमृद्धं वातावरणम् एकम् अभिन्नम् अङ्गम् अस्ति। रिक्तस्थानं तथा च रिक्तस्थानं स्वस्य तथा च समकक्षशिक्षणस्य न, विद्यालयस्य तथा कक्षाशिक्षणस्य न, पठनस्य स्वतः शिक्षणस्य न, साक्षरतायाः भाषायाः शिक्षणस्य। अक्षरसमृद्धं वातावरणं साक्षरतायाः कृते तथा भाषाशिक्षणस्य कृते अत्यन्तम् अनिवार्यमस्ति, अभिन्नमङ्गमस्ति। साक्षरतायामपि अक्षरसमृद्धिः अपेक्षिता वर्तते, भाषाशिक्षायामपि अक्षरसमृद्धं वातावरणम् अपेक्षितमस्ति। अतः चतुर्थः विकल्पः एव साधु। बहुभाषिकतावादः संसाधनरूपम् इत्युक्ते बहुभाषिकतावादः कः? पूर्वं तु एतस्य विषये ज्ञानं कुर्मः। यत्र एकस्यां कक्षायां बहुभाषाभाषिणः छात्राः भवन्ति सा कक्षा बहुभाषिककक्षा भवति। अतः पूर्वम् अयं वादः आसीत् यत् बहुभाषिककक्षायाम् अध्यापनं कठिनं भवति, शिक्षणं सरलं न भवति। परन्तु अधुना बहुभाषिकता संसाधनरूपेण स्वीक्रियते, अथवा बहुभाषिकता कारणात् शिक्षणम् अत्यधिकं रुचिपूर्णं भवति। कथं? युक्तिरूपेण विद्यार्थिनां भाषाणाम् उपयोगः, बह्वीनां भाषाणाम् अध्यापनं, बालस्य भाषायां प्रत्येकं शब्दपर्याये शब्दं दद्यात् किल पाठ्यक्रमे भाषायाः अध्यापनं। युक्तिरूपेण विद्यार्थिनां भाषाणाम् उपयोगः एव बहुभाषिकतावादः संसाधनरूपम्। अर्थात् ये बालकाः विद्यन्ते ते विभिन्नभाषाभाषिणः वर्तन्ते, तेषां भाषाणां युक्तिपूर्वकम् उपयोगः क्रियते चेत् सर्वेपि विद्यार्थिनः बहुभाषाभाषिणः भवितुं शक्नुवन्ति, एकस्य अर्थस्य विभिन्नान् शब्दान् ज्ञातुं शक्नुवन्ति। अतः संसाधनरूपम्। अंकितः एकः दृष्टिहीनः छात्रः भवतः कक्षायाम् अस्ति। भवान् भाषाशिक्षकरूपेण किं कर्तुम् अर्हति? अंकितः दृष्टिहीनः छात्रः अस्ति कक्षायां, भाषाशिक्षकेण किं कर्तुं शक्यते? स्वरशैलीनां योग्यविरामाणां च प्रयोगं कृत्वा स्पष्टं भाषेत, स्पृष्ट्वा अनुभवयोग्यानां वस्तूनां च उपयोगं कुर्यात्। पूर्वं पठामः, अनन्तरम् उत्तरं चिनुमः। अभ्यासार्थं कार्यपत्राणां वैविध्यम् उपरि ध्यानं दद्यात्। कार्यपत्राणां वैविध्यम् उपरि, पत्राणां तु दर्शनं कर्तुं न शक्नोति दृष्टिहीनः छात्रः, अतः समीचीनः विकल्पः नास्ति। भवतः अध्यापने चाक्षुषप्रस्तुतीनां वैविध्येन प्रयोगः स्यात्। चाक्षुषप्रस्तुतीनामपि महत्त्वं दृष्टिहीनस्य छात्रस्य सन्दर्भे उपयुक्तः नास्ति, यतोहि तत्र नेत्रे एव न स्तः। विविधानाम् इङ्गितानां शारीरिकक्रियाणां च बहुलतया उपयोगं करिष्यति अध्यापकः। अध्यापकस्य अङ्गचेष्टानां शारीरिकक्रियाणां वा संकेतानां दर्शनमेव कर्तुं न शक्नोति छात्रः चेत् अधिगमः कथं भविष्यति? अतः प्रथमः विकल्पः साधुः। स्वरशैलीनां, स्वरे एव उदात्तानुदात्तपूर्वकं तथा प्रयोगः, बलं बलाघात इत्यादिकं स्थापयित्वा येन कर्णेन्द्रियेण दृष्टिहीनः छात्रः अपि अनुभवं कर्तुं शक्नुयात्। योग्यविरामाणां च प्रयोगं कृत्वा, यत्र वाक्ये
विरामः अपेक्षितः, विरामचिह्नानि यत्र अपेक्षितानि तेषां प्रयोगः भाषणे करणीयं, व्याख्याने करणीयं, न तु लेखने। अतः श्रुत्वा दृष्टिहीनः छात्रः अनुमानं करिष्यति, भाषायाः अर्जनं करिष्यति। तथा च अनुभवयोग्यानां वस्तूनां च उपयोगं कुर्यात्। आम्, अनुभवयोग्यानां वस्तूनां च उपयोगः। दृष्टिहीनानां कृते भिन्ना लिपिः भवति, अतः तस्याः लिपेः प्रयोगः करणीयः। तथा च वस्तुप्रदर्शनपूर्वकं, न केवलं प्रदर्शनपूर्वकं, पदार्थस्य स्पर्शः कारणीयः। दृष्टिहीनः छात्रः यदा स्पर्शं करोति तदानीं स्पर्शं कृत्वा अध्यापकस्य वाक्यमपि शृणोति। अतः स्पृष्ट्वा कर्णेन च अध्यापकशब्दं गृहीत्वा दृष्टिहीनस्य छात्रस्य अधिगमः भविष्यति। प्रत्येकं भाषायाः एकं स्वकीयं व्याकरणमस्ति। तथा च प्रत्येकं भाषा अस्ति लिपिबद्धा, नियमबद्धा, राज्येन अनुशासिता, केन्द्रेण अनुशासिता। प्रत्येकं भाषा अस्ति स्वकीयं व्याकरणम्। अतः व्याकरणम् एव नियमाः भवन्ति। अतः नियमबद्धा इत्यस्य विकल्पस्य समाहारः अत्रैव वर्तते। अतः लिपिबद्धा अपि भवेत्। प्रत्येकं भाषायाः एकं स्वकीयं व्याकरणम् अस्ति, तथा च प्रत्येकं भाषा अस्ति लिपिबद्धा। यदि भाषायाः स्वकीयं व्याकरणं नास्ति तथा स्वकीया लिपिः न वर्तते चेत् सा भाषा न भवति, अपि तु उपभाषा भवति। अतः एव लिपिबद्धा इति शुद्धम् उत्तरमस्ति। त्रिभाषासूत्रानुसारं तृतीयभाषा अस्ति, काचिदपि विदेशी भाषा एव, सम्पूर्णदेशे समाना, संस्कृतम् एव, हिन्दी हिन्दीतरभाषिणां राज्यानां कृते पृथक्। चतुर्थः विकल्पः साधु। तत्र त्रिभाषासूत्रानुसारं भारतस्य संविधाने अष्टमानुच्छेदे अष्टम्याम् अनुसूच्यां वर्णिताः संगृहीताः भाषाः याः वर्तन्ते तासु काचित् पृथक् भाषा तृतीयभाषारूपेण भवेत्। हिंदी प्रदेशे हिंदी, आंग्लं तथा एका भिन्ना भाषा हिंदीतर भाषिणां कृते एका भिन्ना भाषा। अत्र नियमे तथा दृढ़ता न स्थापिता वर्तते यत् इयम् एव भाषा त्रिभाषा सूत्रे तृतीया भाषा वर्तते, इयमेव भाषा पाठनीया वर्तते। राज्यस्य स्थित्यनुगुणं, भाषा स्थित्यनुगुणं तृतीयभाषायाः चयनं करणीयमस्ति। एका शिक्षिका बेटी बचाओ बेटी पढ़ाओ इति सन्देशम् आधृत्य एकं विज्ञापनपत्रं कक्षायाम् आनीय भित्त्युपरि लेपयति। ध्यानेन निरीक्ष्य तदुपरि एकं परिच्छेदं लेखितुं सा छात्रान् निर्दिशति। अत्र भाषाशिक्षिकया प्रयुक्तं विज्ञापनपत्रं किमस्ति? बेटी बचाओ बेटी पढ़ाओ इति विज्ञापनपत्रं भित्त्यां लेपितं वर्तते। तद्दृष्ट्वा छात्रैः वाक्यानि लेखनीयानि सन्ति। अतः तत् विज्ञापनपत्रं किमस्ति? अनावश्यकसामग्री अस्ति? न, यतोहि भाषायाः वाक्यानि निर्मातव्यानि सन्ति, अतः अनावश्यकसामग्री तु नास्ति। प्रामाणिकसामग्री अस्ति। प्रामाणिक इत्युक्ते तत्र प्रामाणिकतायाः अपेक्षा नास्ति, यतोहि उद्देश्यं किमस्ति? उद्देश्यमस्ति भाषायाः अधिगमः, वाक्यानि निर्मातुं छात्राः समर्थाः भवेयुः। अतः प्रामाणिकसामग्री सा सर्वकारस्य यत् प्रतिवेदनमस्ति ततः तु न आनीतवती। अतः प्रामाणिकसामग्री अपि नास्ति। अभिन्नसामग्री इंटीग्रल मटेरियल अपि नास्ति, यतोहि पाठे तस्याः सामग्र्याः सम्मिलितता न वर्तते। अतः अभिन्नसामग्री अपि न वर्तते। पाठान्तर्गतसामग्री अपि नास्ति।
परन्तु आवश्यकसामग्री अस्ति, वेलिड् मेटीरियल् अस्ति। यतोहि भाषायाः शिक्षणस्य कृते वाक्यानि निर्मातव्यानि सन्ति। तत्र कश्चन प्रसङ्गः अपेक्षितः। प्रसङ्गः वर्तते बेटी बचाओ बेटी पढ़ाओ। अतः प्रसङ्गानुकूलवाक्यानां लेखने छात्राः समर्थाः भवेयुः। तदर्थम् आवश्यकसामग्री वर्तते, वेलिड् मेटीरियल् वर्तते। धारा प्रवाहिता, फ्लुएन्सी अर्थात् धारा प्रवाहितायाः कः अर्थः? सम्भाषणेन पठनेन लेखनेन च सानन्दम् अभिव्यक्तिः। दोषमुक्तं लेखनं, व्याकरणनियमानां स्पष्टं वर्णनं, प्रयोगश्च, शुद्धतया वाक्यानाम् उच्चारणम्। धारा प्रवाहिता, शुद्धतया वाक्यानाम् उच्चारणं यदि कुर्मः परन्तु तत्र गतिः सम्यक् न वर्तते चेत् धारा प्रवाहिता न वर्तते। व्याकरणनियमानां स्पष्टं वर्णनं, प्रयोगश्च, व्याकरणनियमानुकूलं भाषायाः प्रयोगे कदाचित् धारा प्रवाहिता अवरुद्धा भवति। दोषमुक्तं लेखनं, लेखनम् एव धारा प्रवाहिता न भवति, तत्र धारा प्रवाहितायाम् उभयमपि आगच्छति। सम्भाषणेन पठनेन लेखनेन च सानन्दम् अभिव्यक्तिः। साधुः विकल्पः वर्तते, शुद्धम् उत्तरमस्ति। धारा प्रवाहिता नाम सम्भाषणेन अर्थात् प्रसङ्गानुकूल भाषायाः प्रयोगः, आदानप्रदानम्, पठनेन लेखनेन च सानन्दम् अभिव्यक्तिः। भारपूर्णा अभिव्यक्तिः न, सानन्दम् अर्थात् सः ज्ञात्वा वदति छात्रः, ज्ञात्वा लिखति छात्रः। धारा प्रवाहिता। पठनस्य ऊर्ध्वगामी उपागमः इत्यस्य प्राधान्यक्रमः अस्ति। ऊर्ध्वगामी उपागमः, बॉटम अप अप्रोच। ध्वनौ वर्णे वाक्ये शब्दे अक्षरे पूर्वं किम् आगच्छति? कुत्र ध्यानं देयं? पूर्वं ध्वनौ वर्णे वाक्ये शब्दे अक्षरे पूर्वं भवति ध्वनिः। अतः तदनन्तरम् अक्षरम्, अक्षरात् परं वर्णः। यतोहि ध्वनेः समुचितप्रयोगेन अक्षरस्य निर्माणं भवति। पुनः अक्षरं न क्षरते इति अक्षरं, तस्य इतोपि खण्डाः कर्तुं न शक्यन्ते, अतः अक्षरम्। ततः परं वर्णे ध्यानं देयं। वर्णः तु संयुक्तवर्णः अपि भवितुं, यत्र द्वयोः वर्णयोः अपि संयोगः भवितुं शक्यते। अतः तृतीये आगच्छति ध्यानं वर्णे। ध्वनौ अक्षरे वर्णे, ततः परं शब्दे वाक्ये। अतः ध्वनौ अक्षरे वर्णे शब्दे वाक्ये। ध्वनौ अक्षरे वर्णे शब्दे वाक्ये। चतुर्थः विकल्पः साधुः वर्तते। चतुर्थः विकल्पः साधुः। भाषायाः अधिग्रहणस्य सामाजिकविनिमयः, सोशल इंटरेक्शन इति सिद्धान्तमधिकृत्य अधोलिखितेषु का उक्तिः समीचीना? भाषायाः अधिग्रहणस्य सामाजिकविनिमयः, अन्यैः सह सार्थकचर्चाविनिमयस्य कृते भाषाशिक्षार्थिभ्यः आवश्यकः अवसरः प्राप्तव्यः। भाषाविद्यार्थिनां बोधगम्यप्रविष्टिभिः सह मेलनं भवेत्, यासां काठिन्यस्तरः किञ्चित् अधिकः स्यात्। काठिन्यस्तरः अधिकः स्यात्। यदा भाषायाः प्राधान्यम् आपाठ्यक्रमं भवति तदा भाषायाः अधिगमः शक्यः। आपाठ्यक्रमम् यदा विद्यार्थिनां कृते अनुकरणस्य पुनर्बलनस्य च अवसरः दीयते तदा भाषायाः अधिगमः भवति। अत्र सामाजिकविनिमयः इत्युक्ते सामूहिकः विनिमयः, तत्र अर्थपूर्णा चर्चा भवति,
स्वाभाविकतायाः नियमः अत्र कार्यं करोति। अतः अन्यैः सह सार्थकचर्चा विनिमयस्य कृते भाषाशिक्षार्थिभिः आवश्यकः अवसरः प्राप्तव्यः इति साधुत्तरमस्ति। भविष्यानुमानं प्रेडिक्शन एकेन उपकौशलरूपेण सम्बद्धमस्ति। भविष्यानुमानं पठनेन, प्रारूपनिर्माणेन, सारांशकरणेन, टिप्पणीलेखनेन। भविष्यानुमानम् उपकौशलरूपेण सम्बद्धमस्ति। केन सह सम्बद्धमस्ति? पठनेन न, प्रारूपनिर्माणेन, सारांशकरणेन, टिप्पणीलेखनेन। प्रारूपनिर्माणेन, यतोहि प्रारूपनिर्माणे एव अग्रिमकार्ययोजना निर्मीयते। प्रारूपस्य यदा निर्माणं कुर्मः चेत् तत्रैव भविष्यगतपरिणामानामपि संसूचनं क्रियते, सूचना दीयते। अतः प्रारूपनिर्माणेन भविष्यानुमानं सम्बद्धमस्ति। यदा सम्यक् नियुक्त्यवसराणां कृते छात्राः भाषाधिगमं कुर्वन्ति तदा तेषां भाषाधिगमस्य प्रेरणा भवति। किमर्थं भाषाधिगमं कुर्वन्ति छात्राः? नियुक्त्यवसराणां कृते, नियुक्त्यै। अतः नियुक्त्यर्थं या प्रेरणा वर्तते सा कीदृशी प्रेरणा वर्तते? आत्मकेन्द्रिता प्रेरणा, आन्तरिकी प्रेरणा, बाह्यिकी प्रेरणा, कार्योन्मुखी प्रेरणा। कार्योन्मुखी प्रेरणा इति शुद्धम् उत्तरं वर्तते। यतोहि कार्यं वर्तते किञ्चित् कार्यम् अधिकृत्य क्रियमाणाः प्रयासाः यत्र अन्तर्भवन्ति सा प्रेरणा भवति कार्योन्मुखी प्रेरणा। प्रभावकारी भाषाकक्षायाः सर्वाधिकं महत्त्वपूर्णं लक्षणम् अस्ति शिक्षार्थिनां कृते अवसरप्रदानम्। प्रभावकारी भाषाकक्षायाः सर्वाधिकं महत्त्वपूर्णं लक्षणम् अथवा परिभाषा अस्ति शिक्षार्थिनां कृते अवसरप्रदानं। दोषान् न्यूनीकर्तुं, मूल्याङ्कनं कर्तुं, अनुकरणं कर्तुं, वार्ताविनिमयं कर्तुं। दोषान् न्यूनीकर्तुम् अवसरप्रदानं न, मूल्याङ्कनं कर्तुं न, अनुकरणं कर्तुं न, वार्ताविनिमयं कर्तुम् अवसरप्रदानात् विद्यार्थिनां भाषाधिगमः सम्यक् भवति। अतः शुद्धम् उत्तरमस्ति वार्ताविनिमयं कर्तुम्। सम्यक्। एते प्रश्नाः आसन्। प्रथमभाषारूपेण संस्कृतं यैः चितमासीत्, अधुना द्वितीयभाषारूपेण संस्कृतस्य चयनं यैः कृतं वर्तते तेषां कृते। अधोलिखितं गद्यांशं पठित्वा प्रश्नानां विकल्पात्मकोत्तरेभ्यः उचिततमम् उत्तरं चिनुत। कदाचित् कश्चन महात्मा प्रयाणावसरे पिपासाम् अनुभूतवान्। समीपे एव तेन एकः कुटीरः दृष्टः। सः कुटीरः कस्यचित् चर्मकारस्य। महात्मा तम् उपसर्प्य अपृच्छत्, आर्य, किम् अत्र पानाय जलं लभ्येत इति। महात्मानम् उपस्थितं दृष्ट्वा सः चर्मकारः नितरां सन्तुष्टः। सः उत्थाय अन्तः गत्वा जलम् आनीय महात्मने दातुम् उद्यतः। तावता तेन स्वस्य चर्मकारकुलत्वं स्मृतम्। अतः सः अग्रे प्रसारितं हस्तं पृष्ठतः कृतवान्। किं महोदय, किमर्थं जलदाने एवं संकोचः? सः महात्मा पृष्टवान्। तदा चर्मकारः अवदत्, श्रीमन्, अहमस्मि निम्नकुलीयः। मया भवते जलं यद् दीयेत तत् भवेत् पापाय इति। पापपुण्यादिविषये भवतः महती चिन्ता इति हसन् उक्तवान् सः महात्मा। ततः द्वित्राणि पदानि अग्रे निक्षिप्य सः चर्मकारस्य स्कन्धे हस्तं संस्थाप्य अवदत्, महोदय, इदानीं मया भवान् स्पृष्टः, न तु भवता अहम्। तस्मात् यदि पापं प्राप्येत तर्हि तत्तु मया प्राप्येत। अतः इदानीं जलदाने न कापि आपत्तिः। कृपया जलं दीयताम् इति। चर्मकारः तस्मै जलं दत्तवान्।
जलं पीत्वा सः महात्मा उक्तवान्, भ्रातः, भगवतः दृष्ट्या सर्वे समानाः, ये तारतम्यम् आचरेयुः ते तु अज्ञानिनः। स्पृश्यास्पृश्यभेदः मानवेन कल्पितः, तत्र श्रद्धा न करणीया। अहम् इदानीं बुभुक्षितः अस्मि अपि। यदि अद्य भवद्गृहे भोजनं प्राप्येत तर्हि वरं स्यात् इति। भवान् मम गृहे भोजनं कर्तुं सज्जः यत् तत्तु मम सौभाग्याय एव इति सहर्षम् उक्त्वा पाकसज्जीकरणाय पत्नीं सूचयितुं सः चर्मकारः अन्तः गतवान्। अत्र चर्मकारेण सह महात्मनः वार्तालापः प्रदर्शितः अस्ति। चर्मकारः पाकसज्जीकरणाय पत्नीं सूचयितुं गमनसमये कीदृशः आसीत्? उदासीनः, आनन्दितः, भ्रमितः, दुःखितः। आनन्दितः आसीत्, यतोहि सः महात्मा जाति भेदभावं न करोति। अतः पुनः आनन्दस्य द्वितीयं कारणमस्ति, एकः महात्मा मम गृहे भोजनं करिष्यति इत्यपि आनन्दस्य कारणं वर्तते। आनन्दितः। आर्य, किमत्र पानाय जलं लभ्येत इति प्रश्नः केन पृष्टः? चर्मकारस्य तु गृहमासीत्। चर्मकारगृहं कः आगतवान्? महात्मा। अतः केन अयं प्रश्नः पृष्टः? महात्मना। किमर्थं जलदाने चर्मकारस्य संकोचः आसीत्? गद्यांशे आगतमस्ति यत् चर्मकारः एवं चिन्तितवान्, अहं तु निम्नकुलीयः अस्मि, अतः जलदाने संकोचः। सः निम्नकुलीयः आसीत् इति मत्वा तस्य संकोचः उत्पन्नः। हसता महात्मना किमुक्तं? महात्मना हसता महात्मना किम् उक्तम्? इदानीं जलदाने न कापि आपत्तिः, किमत्र पानाय जलं लभ्येत, किमर्थं जलदाने संकोचः, पापपुण्यादिविषये भवतः महती चिन्ता। अत्र वर्तते इति हसन् उक्तवान् सः महात्मा, पापपुण्यादिविषये भवतः महती चिन्ता इति। पापपुण्यादिविषये भवतः महती चिन्ता इति हसन् महात्मा उक्तवान्। हसता महात्मना उक्तम्। महात्मना उक्त्यनुसारं स्पृश्यास्पृश्यभेदः मनुष्येण कल्पितः, अतः श्रद्धा करणीया। मनुष्येण कल्पितः अस्ति वा स्पृश्यास्पृश्यभेदः? आम् अस्ति, परन्तु तत्र श्रद्धा करणीया न। स्पृश्यास्पृश्यभेदः ईश्वरेण निर्मितः न, ईश्वरेण सर्वेपि समानाः निर्मिताः। स्पृश्यास्पृश्यभेदः मनुष्येण कल्पितः, तत्र श्रद्धा न करणीयाम् इति वचनम् उक्तवान् महात्मा। तृतीयः विकल्पः साधुः वर्तते। स्पृश्यास्पृश्यभेदः मानवेन कल्पितः इति वाक्यस्य वाच्यपरिवर्तनेन भवेत्। वाच्यपरिवर्तनेन पूर्वं पश्यामः, एतद् वाक्यं कस्मिन् वाच्ये वर्तते? स्पृश्यास्पृश्यभेदः मानवेन कल्पितः। कर्मवाच्ये अयं प्रयोगः वर्तते, यतोहि मानवेन अत्र कर्तरि तृतीया विभक्तिः वर्तते। कल्पितः इत्यत्र कृतप्रत्ययस्य प्रयोगः। तयोरेव कृत्यक्तक्लर्थाः भावकर्मणोरेव कृत्यप्रत्ययाः भवन्ति। कृत्यप्रत्ययेषु एव परिगणनं भवति गतप्रत्ययस्य तथा कृतवतु प्रत्ययस्य। अत्र कृतप्रत्ययः विद्यते, कल्पितः, भूतकालिकयं प्रयोगः। अतः मानवेन कल्पितः स्पृश्यास्पृश्यभेदः। मानवः स्पृश्यास्पृश्यभेदं कल्पितवान् इति कृतवतु प्रत्ययस्य प्रयोगं कुर्मः।
अत्र वर्तते कः विकल्पः? स्पृश्यास्पृश्यभेदं मानवः कल्पितवान्। मानवाः कल्पितवन्तः किमर्थं न? यतोहि अत्र एकवचने प्रयोगः, अतः एकवचने एव अस्माभिः प्रयोगः करणीयः। स्पृश्यास्पृश्यभेदं मानवः कल्पितवान्, तृतीयः विकल्पः साधु वर्तते। अतः सः अग्रे प्रसारितं हस्तं पृष्ठतः कृतवान् इति वाक्ये विशेषणपदं किमस्ति? सः अतः प्रसारितं हस्तं, हस्तं पृष्ठतः कृतवान्। कीदृशं हस्तं? प्रसारितं हस्तं। हस्तस्य विशेषणपदमस्ति प्रसारितम्, अतः विशेषणपदं प्रसारितम्। अतः इति तु अव्ययपदं वर्तते, सः इति सर्वनामपदं वर्तते, अग्रे इति अव्ययपदं वर्तते, पृष्ठतः तसिल प्रत्ययान्तं पदं अव्ययपदं कृतवान् इति क्रिया वर्तते, कृदन्त क्रिया वर्तते एतत् पदम्। अतः प्रसारितं हस्तं, हस्तस्य विशेषणमस्ति प्रसारितम्। महोदय, इदानीं मया भवान् स्पृष्टः, न तु भवता अहम् इति कः कस्मै उक्तवान्? महात्मा यदा चर्मकारं स्पृष्टवान् तदानीं वदति, महोदय इदानीं मया भवान् स्पृष्टः। अतः महात्मा चर्मकाराय उक्तवान् एतद् वाक्यम्। निर्देशः। अधोलिखितं गद्यांशं पठित्वा प्रश्नानां विकल्पात्मकोत्तरेभ्यः उचिततमम् उत्तरं चिनुत। पुनः एकः गद्यांशः वर्तते, गद्यांशं पठित्वा उत्तराणि देयानि सन्ति। भवन्ति बहवः भारतीयाः अपि तादृशाः ये भारतं सततं निन्दन्ति, भारते लब्धजन्मानं स्वमपि निन्दन्ति, अतः एव ते भारतं परित्यज्य अमेरिकादिदेशेषु स्थातुकामाः भवन्ति। एवं माननेन ते स्वं प्रगतं मन्यन्ते। इमे भारतीयाः तुच्छाः, मलिनाः, असभ्याः, अप्रगताः, कूपमण्डूकबुद्धयः च सन्ति इति अन्ये विदेशीयाः मन्येरन् चेत् ते क्षन्तव्याः स्युः। परं भारतीयाः एव स्वदेशं निन्देयुः चेत् ते कथं क्षमार्हाः भवेयुः? अस्ति काचित् पोलेण्ड् वास्तव्या करोलिनाख्या महिला, भारतीयेन अनुरागगोस्वामिना सा उदूढा, अतः अधुना सा स्वं करोलिना गोस्वामी इति परिचाययति। सा भारतम् अधिकृत्य इत्थम् अभिदधाति, भारतस्य जनजीवनपद्धतिं वीक्ष्य अहं भारते अतीव स्निह्यामि। विश्वस्य सर्वासां समस्यानां समाधानं भारतात् प्राप्तुं शक्यते इत्यत्र अहं विश्वसिमि। एवं सत्यपि भारतं स्वं परिचाययितुं कथं न शक्तं? कथं नान्यदेशाः भारते रुचिं वहन्ति? मनागपि उपद्रवम् अकुर्वाणाः शान्ताः इमे भारतीयाः सर्वस्मिन् अपि जगति शिक्षणे, वाणिज्ये च कौशलेन व्याप्तिं गताः सन्ति चेदपि विदेशीयेषु भारतम् अधिकृत्य कथं विप्रतिपत्तिः अस्ति? अधुनापि अहं यदा यदा यूरोपादिदेशेषु प्रवासं करोमि तदा तदा ते भारते निवसन्तीं मां समुपलक्ष्य आश्चर्यं व्यञ्जयन्तः वदन्ति, करोलिने, इतोऽपि किं त्वं भारते निवससि? मलिनैः असभ्यैः तैः भारतीयैः सह निवसन्ति त्वं मनागपि किं न उद्विग्ना? अहो ते सहिष्णुता, तत्र तव का सुरक्षा? तोऽपि त्वयि बलात्कारः किं न जातः? इत्थं ब्रुवाणैः तैः विदेशीयैः कदापि भारतं दृष्टमेव न। केवलं ते यूरोपीयलेखकैः लिखितं वृत्तपत्रादिषु प्रकाशितं च पठित्वा इत्थम् अभिप्रयन्ति। बहुधा ते एवं मन्यन्ते यत् भारते कापि सभ्यता संस्कृतिः वा नास्ति एव, केवलं तत्र असभ्यजनानां साम्राज्यं वरीवर्तते इति। बाढम् उद्वेजिता अहम् एतस्य श्रवणात्। मया यूरोपदेशाः दृष्टाः, अमेरिकादेशोऽपि दृष्टः, भारतस्य वैशाल्यं वीक्ष्य अहम् आश्चर्यमग्ना अस्मि। यूरोपस्य ये देशाः सन्ति, पोलेण्डादयः, ते भारतस्य राज्यतुल्यपरिमाणाः एव, अतः भारते वैविध्यमस्ति। मया प्रतिज्ञातमस्ति यत् भारतविषयिणीम् इमां विप्रतिपत्तिं निराकर्तुं जगते भारतस्य सम्यक् परिचयः देयः इति। सुन्दरः गद्यांशः, उत्तमः गद्यांशः, भावपूर्णः गद्यांशः आसीत्।
करोलिने इतोपि किं त्वं भारते निवससि इति के पृच्छन्ति करोलिनाम्। यूरोपदेशीयाः यदा सा यूरोपादिदेशेषु प्रवासं करोमि तदा ते यूरोपदेशीयाः पृच्छन्ति करोलिनाम्। अतः यूरोपदेशीयाः इति शुद्धमुत्तरम्। लब्धजन्मानम् इति समस्तपदस्य विग्रहः स्यात्। लब्धजन्मानम्, लब्धस्य जन्मतं, लब्धं जन्म येन सह तं, लब्धा जन्म यस्य सह तं, लब्धानां जन्म तम्। लब्धः जन्म, जन्म इति नपुंसके प्रयोगः अस्ति, अतः न साधु। लब्धस्य जन्म तत्पुरुषसमासः इत्यपि असाधु, यतोहि कस्यचित् अन्यार्थस्य अन्यपुरुषस्य अत्र बोधः भवति, अतः बहुव्रीहि समासः। अधुना विग्रहः कः? लब्धानां जन्म तं न, लब्धं जन्म येन सह। लब्धजन्मा द्वितीयायां विभक्तौ लब्धजन्मानम् इत्थं प्रयोगः। अस्य पदस्य प्रथमाविभक्तौ रूपं लब्धजन्मा इति। लब्धजन्मा इत्यस्य द्वितीयायां विभक्तौ द्वितीयायां विभक्तौ एकवचने लब्धजन्मानम् इति प्रयोगः वर्तते। करोलिना इति नामधेया महिला कस्मात् देशात् आगता? जापान देशात्, चीन देशात्, होलैंड देशात्, पोलैंड देशात्। पोलैंड देशस्य वर्तते करोलिना। अधोलिखितवाक्येषु किं व्याकरणदृष्ट्या उचितम्? अहं भारतात् अतीव स्निह्यामि। स्निह् धातोः प्रयोगे सप्तमी विभक्तिः भवति, अतः अहं भारते अतीव स्निह्यामि। भारते अतीव स्निह्यामि। मनागपि उपद्रवम् अकुर्वाणाः शान्ता हि मे भारतीयाः इति वाक्ये मनागपि इत्यस्य आशयः। मनाग् इति अव्ययपदं वर्तते। मनाग् किञ्चिदपि अल्पमपि इति अर्थः भवति, अतः किञ्चिदपि उपद्रवम् अकुर्वाणाः न कुर्वाणाः शान्ताः। मनागपि किञ्चिदपि। यूरोपदेशान् अमेरिकादेशं च दृष्ट्वा पुनः भारतस्य वैशाल्यं वीक्ष्य करोलिनायाः मनसि किम् उद्भूतम्? आश्चर्यम्। करोलिनायाः विवाहः केन सह अभवत्? चन्द्रस्वामिना सह, विवेकानन्देन सह, अनुरागगोस्वामिना सह इति स्पष्टं गद्यांशे लिखितमेव वर्तते। उचिततमं विकल्पं चित्वा अधोलिखितप्रश्नानाम् उत्तरं प्रदत्तम्। व्याकरणस्य अधिगमेन शिक्षार्थिनां लाभः भवति। व्याकरणस्य अधिगमः यदि भवति चेत् शिक्षार्थिनां लाभः। शब्दज्ञाने, साक्षरतायां, शुद्धतायां, धाराप्रवाहे। शब्दज्ञानं तु शब्दकोशात् अपि भवितुमर्हति। साक्षरतायाः अक्षरज्ञानं तु वर्णमालायाः एव भवति केवलं। धाराप्रवाहितायां तु कारणं प्रसंगानुकूला चर्चा, प्रसंगानुकूलवाक्यप्रयोगः। अतः व्याकरणस्य अधिगमेन शिक्षार्थिनां लाभः भवति शुद्धतायाम्। धाराप्रवाहरूपेण वदन्तः अपि आत्मनः परीक्षणं कर्तुं न शक्नुवन्ति, अहं शुद्धं भाषाप्रयोगं कुर्वन् अस्मि अथवा न। अतः व्याकरणम् अधीत्य एव स्वकीयभाषायाः शुद्धताविषये सर्वेपि ज्ञातुं शक्नुवन्ति शुद्धतायाम्। पार्श्वे स्थिताय सहपाठिने एकस्य वर्षादिनस्य स्वानुभवविषये वर्णनं कर्तुं शिक्षिका छात्रेभ्यः निर्दिशति। शिक्षिका निर्दिशति यत् एकस्य वर्षादिनस्य अनुभववर्णनं करोतु। एवं प्रकारकाभ्यासः पाठ्यपुस्तकपठनस्य नीरसतां दूरीकरिष्यति। अहं तत्तु करिष्यति एव, परन्तु इतोपि उत्तमः विकल्पः वर्तते वा, पश्यामः। कक्षां कोलाहलमयं करिष्यति यदा ते वर्णनं करिष्यन्ति। न, कोलाहलाय प्रेरणा न दीयते।
तेषां विचाराणां मौखिकाभिव्यक्तिकरणे विकासं करिष्यति। आम्, तृतीयः विकल्पः साधु। विचाराणाम् आत्मविचाराणां मौखिकाभिव्यक्तिकरणे विकासः भविष्यति एतेन कर्मणा। कक्षायाम् अनुशासनहीनतां जनयिष्यति न, तेषां विचाराणां मौखिकाभिव्यक्तिकरणे विकासं करिष्यति। अत एव वर्षादिनस्य वर्णनं करोतु इति सहपाठिने छात्रः निर्देष्टव्यः। लेखनस्य प्रक्रियोपागमः प्रोसेस् अप्रोच आवेष्टितानि करोति। लेखनस्य प्रक्रियोपागमः सम्पादनं, विचार विमर्शं, संशोधनं, प्रारूपनिर्माणम्। अत्र प्रथमः क्रमः कः, द्वितीयः क्रमः कः इति वक्तव्यमस्ति। लेखनप्रक्रियायां प्रथमं किं क्रियते? प्रथमं विचारविमर्शं क्रियते। विचारविमर्शः क्रियते। सुन्दरम्। अत्र विचारविमर्शः, अनन्तरं प्रारूपनिर्माणम्, अनन्तरं संशोधनम्, अनन्तरं सम्पादनम्। BDCA पश्यामः। BDCA इति प्रथमः एव विकल्पः साधुः वर्तते। स्वस्य सर्वोत्कृष्टानि पञ्चवस्तूनि स्वपत्राधाने स्थापयन्तु, अन्यानि च अपसारयन्तु इति एका भाषाध्यापिका छात्रान् निर्दिशति। अनन्तरं पञ्चानां वस्तूनां चयनविषये चिन्तनं कर्तुं तान् पृच्छति। एवंविधं चिन्तनं कीदृशमस्ति? वस्तुतः क्रीडाविधिना भाषाधिगमस्य इयं क्रीडा वर्तते। स्वकीये स्यूते अथवा मञ्जूषा या वर्तते, स्वकीये स्यूते सर्वोत्कृष्टानि पञ्चवस्तूनि स्थापयन्तु छात्राः, अन्यानि च अपसारयन्तु इति करणेन किं भवति? समेकितम् आकलनं, समकक्षाकलनं, स्वयमाकलनम्, अध्यापकेन आकलनम्। समेकितम् आकलनं भवति। अधोलिखितेषु संसाधनेषु प्राथमिकस्तरे भाषाधिगमस्य कृते किं सर्वाधिकं महत्त्वपूर्णमस्ति? प्राथमिकस्तरे भाषाधिगमस्य कृते प्रश्नः सम्यक् पठनीयः वर्तते। कक्षापरिवेशवस्तूनि बालसाहित्यं, वृत्तपत्रं, सङ्गणकम्। सङ्गणकं कदाचित् उच्चस्तरस्य कृते भाषाधिगमस्य साधनं भवितुम् अर्हति। वृत्तपत्रं तथा वृत्तपत्रे रुचिं न धरन्ति प्राथमिकस्तरीयाः छात्राः। बालसाहित्यं पठनेपि रुचिः न भवति, ते तु प्रत्यक्षवस्तुभिः अवगमनं कर्तुं शक्नुवन्ति। अतः कक्षापरिवेशवस्तूनि भाषाधिगमस्य कृते सर्वाधिकं महत्त्वपूर्णं। कक्षे एव तादृशानि वस्तूनि स्थापनीयानि येषां द्वारा भाषाधिगमः कारयितुं शक्यः वर्तते। यथा आसन्दः अस्ति, आसन्दं प्रदर्श्य शिक्षकः वदति एषः आसन्दः, इयम् आसन्दिका वा इति। वस्तुप्रदर्शन प्रत्यक्षविधिः अयं वर्तते, प्रत्यक्षोपागमः वा भाषाशिक्षणस्य। प्रत्येकं भाषायाः उत्तमं भाषाशिक्षणं प्रत्यक्षोपागमेन भवति इति सिद्धान्तः वर्तते। छात्राणां मौखिककौशलविकासार्थम् अधोलिखितेषु कः कार्यकलापः सर्वन्यूनं महत्त्वम् आवहति? महत्त्वपूर्णं
महत्वपूर्णः कार्यकलापः नास्ति मौखिककौशलविकासार्थम्। एकस्य घटनाक्रमस्य वर्णनम्, एकस्य वस्तुनः वर्णनं, स्वशब्दैः कथाकथनं, शिक्षकम् अनुकथायाः पुनरुच्चारणम्। अनुकथायाः पुनरुच्चारणे तु तथा बालकानां बुद्धेः प्रयोगः न भवति। स्वशब्दैः कथाकथनं, स्वशब्दैः यदि कथा अस्ति तर्हि कथा तु पूर्वपठिता अस्ति, तर्हि पूर्वपठितायाः कथायाः एव स्वशब्दैः वर्णनं क्रियते चेत् तस्याः कथायाः पदानि अपि मध्ये आगच्छन्ति, अतः उपयुक्तः नास्ति। एकस्य वस्तुनः वर्णनम्, एकस्य वस्तुनः वर्णने तु बहूनां वाक्यानां प्रयोगः कर्तुं न शक्यते, अतः वस्तुनः नाम एव वदिष्यति छात्रः। एकस्य घटनाक्रमस्य वर्णनम्, घटनाक्रमस्य वर्णने तत्र घटनायां घटनाप्रक्रिया भवति, तत्र बहवः पदार्थाः आगच्छन्ति, बहूनां पदार्थानां परस्परं समन्वयः भवति, पुनः घटनायाः कश्चन प्रसङ्गः भवति, अतः प्रसङ्गानुकूलभाषायाः प्रयोगः मौखिक अभिव्यक्तिकौशलं, मौखिकाभिव्यक्तिं समृद्धां करोति। अतः प्रथमः विकल्पः साधुः। एकं पाठं समाप्य पाठे स्थितान् विभिन्नप्रकारकाणि विशेष्यपदानि अनुसन्धाय प्रदत्तमञ्जूषायां लेखितुं छात्रान् निर्दिशति। एतदस्ति उदाहरणम्। पाठं समाप्य अध्यापकः पाठे स्थितान् विभिन्नप्रकारकाणि विशेष्यपदानि अनुसन्धाय प्रदत्तमञ्जूषायां लेखितुं छात्रान् निर्दिशति। अर्थात् अध्यापकः वदति, भोः छात्राः, पाठे कानि विशेष्यपदानि सन्ति चित्वा लिखन्तु इति। एतद् उदाहरणं कस्य अस्ति? ससन्दर्भं व्याकरणं, व्याकरणनियमानां रटनस्य, व्याकरणस्य अध्यापनस्य, व्याकरणानुवादपद्धत्याः। नास्ति, ससन्दर्भं व्याकरणम् इत्यस्य उदाहरणमस्ति। अन्यविकल्पाः असाधवः, न साधवः। अधोलिखितेषु किम् एका अवचेतनप्रक्रिया अस्ति यस्य प्रयोगः बालैः भावसम्प्रेषणार्थं क्रियते? अवचेतनप्रक्रिया का अस्ति? भाषिकक्षमता, भाषाधिगमः, भाषाधिग्रहणं, द्वितीयभाषा। भावसम्प्रेषणार्थं क्रियते अवचेतनप्रक्रिया, स्वयमेव सा प्रक्रिया चलति। द्वितीयभाषा न, भाषाधिग्रहणं न, कस्याचित् भाषायाः तथैव अधिग्रहणं क्रियते चेत् अवचेतनप्रक्रिया न चलति। भाषाधिगमः, भाषाधिगमः तत्र तु चैतन्यत्वं विद्यते। भाषिकक्षमता, लिंग्विस्टिक कॉम्पिटेंस, भाषिकक्षमता जन्मजाता भवति। प्रत्येकमपि बालके जन्मनः एव भाषिकक्षमता काचित् विद्यते। नोम चोमस्की महोदयः एतस्याः क्षमतायाः विषये उक्तवान्। अतः अवचेतनप्रक्रिया भाषिकक्षमता वर्तते। भवान् शिक्षकरूपेण कथं छात्राणां पठनविषयिणीं रुचिं वर्धयितुं शक्नोति? छात्रा अधिकाधिकं पठन्तु, अहं किं कुर्यां तदर्थं शिक्षकः? पाठस्य मातृभाषया अनुवादं कृत्वा प्रश्नानाम् उत्तराणि अधिगन्तुं निर्दिश्य? न, अनुवादविधिना तथा रुचिः न भवति। पुनः प्रश्नानाम् उत्तराणि, प्रश्नैः तु पठनविषयिणी रुचिः न भवति। तान् पाठ्यपुस्तकमात्रं पठितुं निर्दिश्य पाठ्यपुस्तकं पठन्तु इति न, पाठ्यपुस्तकं पठित्वा ते खिन्नाः भवन्ति, रुचिमन्तः न भवन्ति। पाठानां सारांशानां कण्ठस्थीकरणं कारयित्वा कण्ठस्थीकरणम् अपि रटनमपि तथा रुचिपूर्णा क्रिया न भवति बालकानां कृते। रुच्युत्पादकानां वयोपयोगि बालसाहित्यानाम् उपयोगेन आम्, साधुः विकल्पः। रुच्युत्पादकानां वयोपयोगी, वयः उपयोगी, वयसः उपयोगी, अर्थात्
बालकस्य आयुः कियान् अस्ति, कस्मिन् वयसि कीदृशं बालसाहित्यं प्रयोक्तव्यमस्ति, अतः वयोनुगुणं बालसाहित्यस्य उपयोगः तस्मिन् साहित्ये चित्रादिकमपि भवति, रुच्युत्पादकं तत् साहित्यं भवति। तत् साहित्यं पठितुं यदि अध्यापकः निर्दिशति चेत् छात्राः सहजरूपेण रुचिमन्तः पठन्ति इति। छात्राणां भाषाधिगमस्य स्तरस्य आकलनं कर्तुं निम्नलिखितोपायेषु कः सहायकः भवेत्? भाषाधिगमस्य स्तरः ज्ञातव्यः अस्ति। भाषाधिगमः कियान् अस्ति इति मूल्याङ्कनं करणीयमस्ति छात्राणां। तर्हि अध्यापकः किं कुर्यात्? कवितायाः काव्यशास्त्रीयतत्त्वानां छात्रैः शोधनं न। केचन काव्यशास्त्रं पठन्ति, ते काव्यशास्त्रे प्रवीणाः भवन्ति, परन्तु भाषाधिगमस्य स्तरः एतेन ज्ञायते। एकस्याः स्मृतिगतकवितायाः शारीरिकाभिनयेन सह उच्चारणं, तेषां मातृभाषया पाठस्य अनुवादः, स्वतन्त्रतया तेषां विचाराणाम् आदानप्रदानस्य स्वकल्पनायाः अभिव्यक्तेः च अवसरप्रदानं, चतुर्थः विकल्पः साधुः। विषयस्य स्थितेश्च ज्ञानस्य आधारेण छात्राः श्रुतस्य परिच्छेदस्य विशिष्टमर्थम् अभिज्ञातुं शक्नुवन्ति। विषयस्य तथा स्थितेः ज्ञानं कृत्वा श्रुतस्य परिच्छेदस्य विशिष्टमर्थम् अभिज्ञातुं शक्नुवन्ति। तथैव श्रुतानां वाक्यानां शब्दानां शब्दसमूहानां सन्देशस्य घटकानाम् अर्थम् अभिजानन्ति। सन्देशस्य व्याख्यानस्य एवंविधः मार्गः अस्ति। मिश्रितोपागमः, ऊर्ध्वगामी कौशलम्, अधोगामी उपकौशलं, समग्रभाषोपागमः। समग्रभाषोपागमः अस्ति, होल लैंग्वेज अप्रोच। तत्र विषयस्यापि ज्ञानं, स्थितेऽपि ज्ञानं, बलाघातः सामसन्तानादिकं तत्रैव भवति। समग्रभाषोपागमः वास्तविक परिस्थित्याम् उपयोक्तव्य व्यवहारः, वाक्व्यवहारः, भाषाव्यवहारः समग्रभाषोपागमे एव भवति। छात्राणां भाषाविकासार्थं प्रतिपुष्टिकरणार्थम् अधोलिखितमार्गेषु कः श्रेयस्करः? छात्राणां भाषाविकासार्थं प्रतिपुष्टिकरणार्थं कक्षायां छात्राणां दोषाविष्करणेन तेषां मनः खिद्यते, चिन्तयित्वा तेषां दोषान् प्रति औदासीन्यं दर्शयेत्। न, तथा औदासीन्यं समीचीनं नास्ति। दोषाः अपि ज्ञेयाः एव सन्ति। छात्राणां त्रुटीनां झटिति एव शिक्षकेण संसूचनं न। येषां छात्राणां भाषाव्यवहारः अत्यन्तं समस्यापूर्णः, तेषामेव छात्राणां कृते प्रतिपुष्टिः करणीया। न, तथा नास्ति। सर्वेषां कृते प्रतिपुष्टिः अपेक्षिता वर्तते। शिक्षकः त्रुटीनां विश्लेषणं कृत्वा संशोधनस्य कृते योग्यां योजनाम् अवलम्बेत्, तथा च मातृभाषाणां व्यवधानकारणेन ये दोषाः दृश्यन्ते तेषां कृते औदासीन्यं पालयेत्। चतुर्थः विकल्पः साधुः वर्तते। योग्यां योजनाम् अवलम्बेत्। योजनापूर्वकम् अर्थात् क्रियात्मकानुसन्धानं कृत्वा त्रुटीनां निदानम् उपचारश्च कर्तव्यौ। पाठ्यपुस्तकात् बहिः गन्तव्यम् इति उक्तेः अर्थः। पाठ्यपुस्तकात् बहिः गन्तव्यम्। पाठ्यपुस्तकानां काठिन्यस्तर छात्राणां बोधस्तरात् बहिः भवति न। पाठ्यपुस्तकस्तरगत किञ्चित् ऊर्ध्वस्तरे पाठनं, पाठ्यपुस्तकम् अतिरिच्य अन्यसंसाधनानां वितरणं, पाठ्यपुस्तकसमाप्तिः न अत्यन्तम् आवश्यकम्। पाठ्यपुस्तकस्तरात् किञ्चित् ऊर्ध्वस्तरे पाठनं, न। तृतीयः विकल्पः साधु वर्तते। पाठ्यपुस्तकम् अतिरिच्य अन्यसंसाधनानां वितरणं करणीयमस्ति। पाठ्यपुस्तकम् एव अधिगमाय प्रयोक्तव्यम् इति नास्ति, अन्यसंसाधनानामपि उपयोगः कर्तव्यः। अन्यसंसाधन यथा पत्रं वितरणीयमस्ति, अथवा यथा दैनिक उपयोगी धातवः ये वर्तन्ते तेषां
तादृशपत्राणामपि वितरणं करणीयं भवति। भाषायाः एकस्य पाठस्य पाठनसमये शिक्षिका विज्ञानस्य सामाजिकविज्ञानस्य च पाठस्य उपयोगं कृत्वा तं पाठं पठितुं छात्रान् निर्दिशति। यतः इतरविषयस्य पाठस्य सम्बद्धभाषा विषयस्य पाठेन सह अस्ति, एवं विधा उपागमः कथ्यते। वस्तुतः किमस्ति एतस्मिन् सिद्धान्ते, सम्पूर्णेऽपि पाठ्यक्रमे, सम्पूर्णायामपि पाठ्यचर्यायां भाषायाः व्याप्तिः अस्ति, भाषा सर्वत्र वर्तते इति सिद्धान्तमनुसृत्य अयं प्रश्नः वर्तते। भाषाया एकस्य पाठस्य पाठनसमये शिक्षिका विज्ञानस्य सामाजिकविज्ञानस्य च पाठस्य उपयोगं कृत्वा तं पाठं पठितुं छात्रान् निर्दिशति। सम्यक् अस्ति। विषयः भाषाशिक्षणम्, आन्तरविषयकः इंटरडिसिप्लिनरी, आपाठ्यक्रमं भाषा, बहुभाषाशिक्षणम्, आपाठ्यक्रमं भाषा इति उपागमः भवति। आपाठ्यक्रमं भाषा। सम्भाषणकौशलम् उत्कृष्टतया वर्धयितुं शक्यते यदि छात्राः सम्भाषणसमये त्रुटिनिवारणं कुर्युः। सम्भाषणकौशलं त्रुटिनिवारणं कुर्युः सम्भाषणसमये, तदा तु बाधा भविष्यति, संवादाः सम्यक् न भविष्यन्ति, सम्प्रेषणे बाधा भवति। यदि छात्राणां कृते दुरूह जटिलपाठान् पठितुम् अवसरः दीयते, तदापि सम्भाषणकौशलं, सम्भाषणं नाम सम्यक् भाषणं, यत्र विचाराणाम् आदानप्रदानं। सम्भाषणस्य एका प्रक्रिया वर्तते, यत्र वक्ता वर्तते तथा च माध्यमः तथा ग्रहणकर्ता वर्तते। यावत् पर्यन्तं वक्तुः विचाराः ग्रहणकर्तुः पार्श्वे न गच्छन्ति तावत् पर्यन्तं सम्प्रेषणं पूर्णं न भवति। कथं पूर्णस्य ज्ञानं क्रियते? यदा वक्ता वदति, कश्चन माध्यमः अपि उपयुज्येत, पुनः ग्रहणकर्ता ग्रहणं करोति, ततः परं प्रतिपुष्टिं ददाति शारीरिकभाषया। अतः यदि छात्राः शिक्षकेण प्रस्तुतम् आदर्शम् उच्चारणं शृणुयुः न, प्रकृतजीवनपरिस्थितौ भावादानप्रदानं यदि छात्रैः क्रियते चेत् सम्भाषणकौशलम् उत्कृष्टतया वर्धयितुं शक्यते। प्रकृत उपस्थित जीवनपरिस्थितौ भावानाम् आदानप्रदानं यदि छात्रैः क्रियते, प्रत्यक्षोपागमः अस्ति। अस्तु, अहम् आशासे यत् विश्लेषणं सम्यक् जातं, भवतां समेषाम् उपकाराय इदं कार्यं भवेत्, लाभः भवतु। जयतु संस्कृतं, जयतु भारतम्।